नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अत्र तत्पुरुषसमासः इति विषये पुनस्मरणं जायमानम् अस्ति। तत्र गतवर्गे पञ्चमी तत्पुरुषसमासः इति पर्यन्तं प्राप्तं। तदनन्तरं सप्तमी तत्पुरुषसमासे अत्र प्रथमं सूत्रमासीत् सप्तमी शौण्डैः इति। तत्र सप्तम्यन्तं पदं शौण्डादिगणे ये शब्दाः सन्ति तैः सह सप्तम्यन्तं पदं समस्यते इति तत्र सप्तमी तत्पुरुषसमासस्य प्रथमसूत्रं। तत्र शौण्डादिगणे शौण्डः धूर्तः कितवः कितव व्याड प्रवीणः संवीतः अन्तर् अदि पटुः पण्डितः कुशलः चपलः निपुणः इति विशिष्टशब्दाः सन्ति तस्मिन् गणे। आकृतिगणः इति नास्ति, विशिष्टशब्दाः एव सन्ति तस्मिन् गणे। केवलं तैः सह सप्तम्यन्तं पदं समस्यते। तदर्थं तत्र अक्षेषु शौण्डः निपुणः अक्षेषु धूर्तः इत्यादीनि उदाहरणानि सम्भवन्ति तत्र। एवं तत्र अदि इति शब्दस्य शब्देन सह अपि सप्तम्यन्तपदस्य समासः भवति। तत्र अधिशब्दस्य अधिरीश्वरे इत्यनेन स्वस्वामिभावसम्बन्धे अधिशब्दस्य कर्मप्रवचनीयसंज्ञा भवति। तर्हि तत्र किं भवति इति चेत् यस्मात् अधिकं यस्य च ईश्वरवचनम् इत्यनेन अधिशब्दस्य योगे स्वामिनः सप्तमी विभक्तिः भवितुमर्हति। अत्र स्वशब्दस्यापि सप्तमी विभक्तिः भवितुमर्हति। यदा स्वामिवाचकस्य सप्तमी विभक्तिः भवति तदानीं सप्तमी तत्पुरुषसमासः भवति। यथा ईश्वरे अदि भूमिः इति वयं वदामः चेत् तदानीम् अधिशब्दस्य अदि इति शब्दः स्ववाचकः अस्ति, ईश्वरः इति स्वामिवाचकः अस्ति। तर्हि स्वामिवाचकशब्दस्य सप्तमी विभक्तिः अदि ईश्वरे इत्यत्र समासः जायते। ईश्वरयोग अदि तत्र प्रत्ययः भवति, तदितान्तप्रत्ययः भवति इति कृत्वा समासप्रक्रियां कृत्वा ईश्वराधीनः इति समासपदं जायते इति अस्ति। तदनन्तरं तत्र अदि इत्यस्य विशेषः अस्ति। एवम् अन्तर् इति शब्दः अपि अस्मिन् गणे अस्ति। अन्तर् शब्दस्य योगे अधिकरणप्रधानः अस्ति अन्तर्शब्दः, अतः अव्ययीभावसमासः अपि भवितुमर्हति। यदा अधिकरणप्रधानः नास्ति तदानीं तत्र सप्तमी तत्पुरुषसमासः अपि भवितुम् अर्हति। वने अन्तः वनान्तः इति, वने अन्तर् इति वनस्य मध्ये इत्यस्मिन् अर्थे वने अन्तः वनान्तः वनान्तः प्रदेशः इत्यस्मिन् अर्थे वनान्तः इति तत्र सप्तमी तत्पुरुषसमासः अस्ति। वने इति चेत् अव्ययीभावसमासः अन्तर्वणम् इति तत्र णत्वमपि भवति, अन्तर्वणम् इति तदपि अस्माभिः दृष्टम्। इदानीं ततः अग्रे तत्र सिद्धशुष्कपक्वबन्धैश्च इति तत्र सरला भगिनी वदति वा सूत्रार्थः, उदाहरणम् एकम्? आं भगिनि, सिद्धशुष्क किमस्ति, सिद्धशुष्क पक्वबन्धैश्च अनेन यदि एते शौण्डैः यद्गणे ये शब्दाः सन्ति तेषां विहाय एते शब्दे सप्तमी सुबन्तशब्देन सह एते शब्दाः ये प्रयुक्ताः सन्ति तेषां सप्तमी तत्पुरुषसमासः भवति। उदाहरणं सिद्ध अस्ति। सिद्ध इत्यस्य अर्थं द्वयं भवति। एक यदि अकर्मकधातुः अस्ति तत्र उत्पन्ने इति भवति, यथा साकाङ्क्षे सिद्ध भवति। साकाङ्क्षे सिद्धपुरुषः इति यदि वयं सर्वे साकाङ्क्षे सिद्धपुरुषः इति प्रसिद्धः अस्ति इति वयं वक्तुं शक्नुमः। इति तस्य सिद्धपुरुषः तत्र उत्पन्नः भवति तस्मिन् देशे इति साकाङ्क्षे इति भवति सप्तमी पदं। तस्य योगे सिद्ध इति उत्पन्नः भवति तस्मिन् देशे इति पुरुषः उत्पन्नः आसीत्, तस्य सिद्धपुरुषः इति वयं इति वदामः। सिद्ध भवति पुरुषस्य विशेषणं। तो साकाङ्क्षे सिद्ध इति भवति सप्तमी सत्पुरुषसमास।
यदि ज्ञातम् इति वदामः, यदि विश्वे सिद्ध, यस्य विश्वस्य ज्ञानं तस्य अस्ति, तो विश्वे सिद्ध इति वयं वक्तुं शक्नुमः। विश्वे सिद्ध इति अस्ति, विश्वे सिद्ध रामः इति विश्वस्य ज्ञानं तस्मिन् अस्ति इति वक्तुं शक्नुमः। अत्र अस्ति काम्पल्ये। किमर्थं विश्वस्य ज्ञानम् इति वदति? अत्र षष्ठी नास्ति खलु? न, विश्वे सिद्ध, विश्वे विश्वे तो विश्वे सिद्ध इति विश्वे इति सिद्ध अस्ति। तत् विश्वे ज्ञातः अस्ति इति अर्थः खलु? विश्वे ज्ञातः विषयः। अस्तु, विश्वे ज्ञातविषयः अस्ति। शुष्क इति अकर्मक भवति। तत्र आतपे शुष्क आम्रफल इति वयं वक्तुं शक्नुमः। छायायां शुष्क, स्थाल्यां पक्व इति, स्थाली इत्यस्य सप्तमी भवति। स्थाल्यां पक्व अन्नम् इति वक्तुं शक्नुमः। पक्व अन्न, पक्वम् अन्नं वदामः। पक्वम् इति, पक्वः इति पदं तप्रत्ययान्तशब्दः, तप्रत्ययान्तशब्दः इति कृत्वा पक्वम् इत्यपि भवति। पक्वम् आम्रफलम्। स्थाल्यां पक्वम् इति यदि वदामः, स्थाल्यां पक्वम् आम्रफलम्। अस्तु। कुम्भ्यां पक्व इति अपि अस्ति। घटे पक्व, घटपक्व। अस्तु। बन्ध तत्र अस्ति किञ्चित् विशिष्टं। बन्धपदं अस्ति यथा चक्रबन्ध, तत्र अलुक् समासः भवति। चक्रे बन्ध अपि विकल्पेन भवति। चक्रबन्ध वा चक्रे बन्ध भवितुं शक्नोति, किन्तु यदि हस्तबन्ध अस्ति, हस्ते बन्ध, तस्य इति हस्तबन्ध बहुव्रीहिसमासः अपि भवितुं शक्नोति। अन्यपदस्य तत्र भवति, तो तत्र इति वयं किमर्थं बहुव्रीहिसमासः वदति? अत्र तु तत्पुरुषसमासः एव खलु? किन्तु भवती उक्तवती हस्तबन्ध यदि समासपदं वयं पश्यामः, तत्र वाक्यस्य अनुगुणम् इति हस्ते बन्ध वा हस्तबन्ध यस्य स इति वक्तुं शक्नुमः। साधु। इत्युक्ते प्रसङ्गः, अन्यः प्रसङ्गः अस्ति चेत् तथा वक्तुं शक्नुमः। अत्र बन्धः इति शब्दः, हस्ते बन्धः इति अत्र तत्पुरुषः एव। अस्तु। अत्र तत्पुरुषसमासः, परन्तु भिन्नप्रसङ्गः अस्ति चेत् तत्र अन्यसमासः अपि भवितुमर्हति, परन्तु अत्र तत्पुरुषसमासः। अस्तु, समीचीनं। तर्हि इदानीम् अग्रे द्वांक्षेणे क्षेपे इति उदाहरणं तत्र वंशी भगिनी वदतु। बहूनि उदाहरणानि इति मास्तु, केवलम् एकम् उदाहरणं पर्याप्तम्। भगिनी, सिद्ध इति धातोः केवलं एकस्मिन् अर्थे एव अत्र सप्तमी विभक्त्यां समासः भवति खलु? परीक्षार्थं सिद्धा वा इति बहवः पृच्छन्ति खलु? तत्र समासः न भवति खलु? परीक्षा सिद्धा इति। परीक्षा सिद्धा इति वा? परीक्षा सिद्धा सप्तम्यन्तं पदं कुत्र अस्ति अत्र? न, तत्र तु चतुर्थी अस्ति, तत्र तु समासः न भवति खलु इति मम प्रश्नः। वाक्यं वदतु। चतुर्थी कथं? परीक्षार्थं सिद्धा वा? श्वः परीक्षा अस्ति, भवती परीक्षार्थं सिद्धा वा इति। भवती परीक्षार्थं भवती सिद्धः वा? परीक्षार्थं भवती सिद्धः वा इति पृच्छति चेत् सिद्धः अस्ति, परीक्षार्थं सिद्धः अस्ति इति। परीक्षार्थं इति तत्र इदानीं तत्र व्यस्तप्रयोगं प्रयुज्य वदतु। परीक्षाय सिद्धा वा? परीक्षायै खलु? परीक्षायै, सत्यं। परीक्षायै
परीक्षायै अयं न अत्र तु तत्र क्रियाविशेषणमस्ति खलु क्रियाविशेषणमस्ति तत्र परीक्षार्थं सिद्धः सिद्धधातोः क्रियाविशेषणमस्ति परीक्षार्थम् अहं खादनार्थं सिद्धा अस्मि इति क्रियाविशेषणमस्ति तत्र तत्र सिद्ध इत्यस्य अर्थः भिन्नः खलु तत्र सिद्धः इत्युक्ते रेडि इत्यस्मिन् अर्थे अस्ति रेडि इत्यस्मिन् अर्थे अस्ति अत्र तु उत्पन्नः इति किमपि अकम्प्लिश्ड् अत्रापि सेम् परीक्षे सिद्धः इति भवति वा परीक्षायां परीक्षायां सिद्धः इति न तथा नास्ति अत्र सिद्धः इत्यस्य उत्पन्नः अथवा ज्ञानम् इति अर्थः अस्ति अत्र अतः तत्र सिद्धः इत्युक्ते रेडि इत्यस्मिन् अर्थे अस्ति खलु तत्र रेडि इत्यस्मिन् अर्थे अस्ति खलु सिद्धः तस्मिन् अर्थे तत्र समासः नास्ति अत्र सप्तमी तत्पुरुषसमासः तु नास्ति न सप्तमी तु भवितुमेव न अर्हति तस्मिन् अर्थे समासः न भवति केवलम् अटेन्ड् अकम्प्लिश्ड् इत्यर्थे तदपि लिमिटेड् अर्थे एव समासः भवति खलु आमां लिमिटेड् अर्थे सिद्धः इति तस्मिन् अर्थे एव भवति अत्र यस्मिन् अर्थे भवत्या अयं शब्दः प्रयुक्तः तस्मिन् अर्थे तु नास्ति समासः अपि च प्रसङ्गे अपि तत्र सप्तम्यन्तपदमपि नास्ति अस्तु भगिनि अस्तु हा द्वाङ्क्षेण क्षेपे इति सूत्रमस्ति तत्र सप्तम्यन्तं सुबन्तं द्वाङ्क्ष्वाचिना सुबन्तेन सह समिष्यते निन्दार्थे अर्थे इति भवति द्वाङ्क्षः इत्युक्ते काकः इति अस्ति अयं समासः नित्यसमासः नास्ति यतोहि तत्र उदाहरणं किम् अस्ति इत्युक्ते तीर्थे काकः इव इति उदाहरणमस्ति तीर्थकाकः इति उदाहरणं व्यस्तप्रयोगे इव इति शब्दस्य प्रयोगः अस्ति इति कारणात् तत्र इव इति शब्दः निन्दा गम्यते इति कारणात् व्यस्तप्रयोगे अपि तत्र निन्दा गम्यमानः अस्ति समासे अपि निन्दः गम्यमानः अस्ति परन्तु खट्वाक्षेपे इत्यस्मिन् तत्र नित्यसमासः अस्ति यतोहि तत्र इव शब्दः नास्ति यदि व्यस्तप्रयोगः कुर्मः तत्र तु निन्दा न गम्यते अतः तत् अस्मिन् समासे तु इव शब्दप्रयोगे तत्र यदि व्यस्तप्रयोगे कुर्मः तीर्थः काकः इव इति व्यस्तप्रयोगः अस्ति इति कारणात् अयं समासः तीर्थे काकः तीर्थे एव अस्ति किल भगिनि तीर्थे तत्र गुरुकुले इति काकः इव इति कारणात् तत्र द्वयोः समासयोः मध्ये भेदः किमस्ति इत्युक्ते तत्र इव शब्दस्य प्रयोगः अस्ति इति कारणात् एव क्षेप निन्दार्थे अपि तत्र अपि निन्दार्थे अस्ति अयं समासः निन्दार्थे अस्ति परन्तु सप्तमी तत्पुरुषसमासः अस्ति तत्र तु तृतीयतत्पुरुषसमासः अस्ति इति समीचीनम् अग्रिमसूत्रं कृत्यै ऋणे अहं वदामि वा भगिनि आमां भवती वदतु अस्तु कृत्ये ऋणे इति सूत्रमस्ति सप्तम्यन्तं पदं कृत्यप्रत्ययान्तशब्दैः सह विकल्पेन समस्यते सप्तमी तत्पुरुषसमासः भवति कुत्र भवति इत्युक्ते ऋणे इति अर्थे गम्यमाने इति सूत्रार्थः अस्ति इत्युक्ते ऋणम् इत्युक्ते तत्र निश्चितकालः यत् वयं स्वीकुर्मः ग्रहणम् इति तत्र किमपि धनं वा निश्चितकालः यावत्पर्यन्तं वयं स्वीकुर्मः तत्र ऋणम् इति वदामः अतः तत्र यद्यपि तत्र कृत्यै इति उक्तं सर्वे कृत्यप्रत्ययाः तत्र सन्ति वा इत्युक्ते नास्ति सप्त कृत्यप्रत्ययाः सन्ति तव्य तव्यत् यत् अनियर् क्यप् ण्यत् केलिमर् इति चिन्तयामि तस्मिन् तु यत् इति प्रत्ययेन तत्र समासः भवति अन्येषां न भवति तत्र उदाहरणमस्ति
मासे देयं ऋणम् इति चिन्तय मासे देयं ऋणं मासे देयम् इति अस्ति मासे अवश्यं देयम् इति अस्ति तत्र ऋणम् इति शब्दः निश्चितकालः इति यत् ग्रहणं भवति तस्यैव तत्र समासः भवति यस्मिन् तत्र निश्चितकालः नास्ति तस्मिन् तु सप्तमी तत्पुरुषसमासः न भवति अपि च तत्र अलुक् समासः अपि भवति इति चिन्तयामि तत्र विस्मृतवती तत्पुरुषे कृति बहुलम् इति सूत्रेण तत्र अलुक् समासः अपि भवति इति कारणात् मासे इति सप्तमी विभक्ति तत्र श्रूयमाणः अस्ति इति कारणात् मासे देयम् इति समासः भवति मासे देयं ऋणम् इति व्यस्तप्रयोगः अपि भवितुम् अर्हति समीचीनम् अन्यत् किमपि वक्तव्यं भवति तत्र उदाहरणं विपरीत उदाहरणमस्ति मासे देया भिक्षा इति अस्ति तत्र तु भिक्षा इति निश्चितकालः नास्ति इति कारणात् तत्र तस्मिन् तु सप्तमी तत्पुरुषसमासः न भवति यतोहि भिक्षा तु निश्चितकालस्य ऋणं नास्ति इति कारणात् तत्र सप्तमी तत्पुरुषसमासः न भवति अवश्यं भावः नास्ति भिक्षायाम् अवश्यं दातव्यम् इति नास्ति अवश्यं दातव्यम् अवश्यं कर्तव्यम् इति नास्ति इति कृत्वा सप्तमी तत्पुरुषसमासः न भवति अस्तु समीचीनं तर्हि अग्रिमसूत्रमस्ति संज्ञायाम् इति तत्र कः वदति उमा भगिनी वक्तुमिच्छति वा पठामि वदतु वदतु पठनस्य आवश्यकता नास्ति वदतु सूत्रार्थः कः संज्ञायां सप्तम्यन्तं पदं सुबन्धेन सह अहं न वक्तुं शक्नोमि अस्तु तर्हि नास्ति चिन्ता तत्र किं विजया भगिनी वक्तुमिच्छति वा संज्ञायाम् आं महोदय नमस्कारः संज्ञायाम् इति विषये अत्र सप्तम्यन्तपदं सुपासः समस्यते इति तत्र दत्तम् अत्र एतत्तु विभाषा इत्यस्य अधिकारे अस्ति अनन्तरम् अत्र समासः नित्यः यतोहि विग्रहवाक्येन अत्र संज्ञायाः बोधः न ज्ञायते अतः तत्र समासान्तमेव संज्ञायाः प्रवीति उत्पद्यते इति अस्ति अत्र इदानीं किम् संज्ञायाः प्रतीतिः अत्र विग्रहवाक्येन अत्र किं श्रोतुं शक्यते चेत् न बुध्यते इति इत्यतः तत्र समास अभावः भवति समास अभावः पक्षे न समास अभावः इति न नित्यसमासः भवति अत्र समास अभावः इति न समासः नित्यरूपेण भवति यतोहि संज्ञायाः बोधः समस्तपदेन एव जायते न तु व्यस्तप्रयोगेन अतः इति कृत्वा समासः नित्यः अतः व्यस्तप्रयोगः इति न भवति तत्र समासः उदाहरणं किम् उदाहरणम् अत्र अरण्ये अत्र अरण्ये तिलकाः इति अस्ति अरण्ये तिलकाः इति संज्ञापदमस्ति अत्र अतः संज्ञार्थस्य विवक्षायां संज्ञायाम् इति अस्ति इदानीं भवत्या उक्तम् अत्र नित्यसमासः अत्र विग्रहवाक्यम् अत्र किमपि नास्ति एव अरण्ये तिलकाः इति सप्तमी अत्र सूचयति इति संज्ञापदं सूचयति अरण्ये इत्यत्र अलुक् अपि भवति विभक्तेः अलुक् भवति इति विशिष्टप्रयोगः अस्ति तावदेव इत्युक्ते सामान्यतया वयं पश्यामः इति नास्ति कुत्रचित् तत्र साहित्येषु वयं पश्यामः केवलम् अस्माकम् अवगमनार्थम् अत्र अस्ति एतादृशसूत्रम् अस्ति
संज्ञायाम् इति सूत्रेण अत्र समासः जायते इति तावदेव। एतानि बहूनि पदानि सन्ति, वने किंशुकाः, अरण्ये माषाः, वने हरिद्रकाः इत्यादयः। अस्तु, तर्हि इदानीं अस्तु, अग्रिमसूत्रमपि वदतु। तेन अहोरात्र अवयवाः। तेन अहोरात्र अवयवाः इति अस्ति। अत्र अहः अवयवाः इति रात्रि अवयवाः च सप्तम्यान्ताः पदं सूचयति। अत्र प्रत्यययोजनेन समस्यन्ते। अनन्तरम् अत्र एतत्तु विकल्पेन अपि तत्पुरुषसमासः भवति इति। अनन्तरं दिनस्य रात्रेः च अवयववाचि सप्तम्यन्तं सुबन्तं तप्रत्ययेन तप्रत्यययोजनेन एव तत्र समस्यन्ते इति अस्ति। अहोरात्र अवयवाः इत्युक्ते दिनस्य अवयववाचि शब्दाः। तावदेव महोदय। अत्र अहोरात्र अवयवाः उदाहरणम् अत्र पूर्वमेव वयं दृष्टवन्तः। पूर्वाग्ने कृतं पूर्वाग्ने कृतम् इति सप्तमीपदं सूचयति। पूर्वाग्नम् इत्युक्ते आम्, अनन्तरं हकारः श्रूयते। पूर्वाग्नम् इत्युक्ते अत्र दिनस्य पूर्वभागः, एतदेव समयः सूचयति अत्र। पूर्वाह्नम् इत्यत्र कीदृशसमासः? पूर्वाह्नं समासः अत्र द्वितीयसमासः एव सूचयति खलु महोदय? द्वितीयसमासः खलु? पूर्वाह्नम् एकदेशी समासः। एकदेशी। अस्तु, समयः सूचयति एकस्मिन् पक्षे, अतः एकदेशसमासः वा महोदय? न, तत्र सूत्रं किम् अस्ति? पूर्व अधर अपर उत्तर किमस्ति सूत्रं? तत्र पूर्व अपर अधरोत्तरम् एकदेशी नैकाधिकरणे इति सूत्रेण एकदेशी समासः। अन्नः इत्यस्य अवयवः अस्ति पूर्वभागः इति कृत्वा अवयव अवयवीभावः। अन्न इत्यस्य एकदेशः अस्ति पूर्वः इति शब्दः इति कृत्वा तत्र अवयव अवयवीभावः अस्ति। तर्हि अन्नः पूर्वम् इति समासे तत्र पूर्वाण्णः इति भवति। पूर्वाण्णः इति भवति समासपदं। तर्हि पूर्वाण्णे कृतं पूर्वाण्णकृतम् इति सप्तमी तत्पुरुषसमासः। आम्, धन्यवादः। अस्तु, समीचीनं। तर्हि इतोपि भगिनी एकः प्रश्नः। एतस्मिन् सूत्रे केवलं रात्र अहो एव पदानि प्रयुक्तं भवति, न तु पर्यायवाचि लके दिनम् इति न भवति साधु? न, केवलं रात्रि अपि च अन्नः शब्दः, अह शब्दः, अहन् शब्दः। अस्तु, तर्हि इतोपि त्रीणि सूत्राणि सन्ति, इतो विशिष्टानि सन्ति। कुत्रचित् एव वयं पश्यामः, तर्हि केन वक्तुं शक्यते? अत्र किं शुभदा भगिनी वक्तुमिच्छति वा? किं भगिनी, क्षम्यताम्? सूत्रार्थः तत्र क्षेपे पात्रे समितादयः च इति त्रीणि सूत्राणि। सूत्रार्थः उदाहरणम्। न भगिनी, मम ज्ञानं नास्ति, क्षम्यताम्। अस्तु, नास्ति चिन्ता। तर्हि तत्र मेहुल् महोदय वक्तुमिच्छति वा? आम्, अधुना वक्तुं शक्नोमि। श्रूयते खलु? आं, श्रूयते, वदतु। प्रथमसूत्रमस्ति तत्र। अत्र विशिष्टशब्दः अस्ति तत्र इति सप्तम्यन्तं पदमस्ति। तेन सह यदि तान्त अन्यत् प्रत्ययः अन्यत् शब्दः अस्ति तर्हि तयोः मध्ये समासः भवति, तत्पुरुषसमासः विकल्पेन भवति। तर्हि उदाहरणरूपेण तत्र भुक्तम् इति अस्ति चेत् विकल्पेन तत्र भुक्तम् इति समस्तपदम्, अथवा तत्र भुक्तम् इति व्यस्तप्रयोगः अपि शक्यते। अत्र तद् इति प्रातिपदिकमस्ति, तस्य
योगे अत्र सप्तम्यास्त्रल् इति एकं सूत्रमस्ति तेन अत्र त्रल् इति प्रत्ययः योजयामः चेत् तत्र इति रूपं निष्पन्नं भवति तर्हि एतस्य शब्दस्य अव्ययसंज्ञा अपि भवति अपि च तत्र इति प्रातिपदिकं सप्तम्यन्तम् अस्ति अतः तेन सह यदा भुङ्क्तम् इति तान्तशब्दः अस्ति चेत् तत्र इति सूत्रेण विकल्पेन सत्पुरुषसमासः भवति अतः तत्र भुक्तम् अथवा तत्र पीतं तत्र खादितं तत्र कृतम् एतादृशानि उदाहरणानि विद्यन्ते अस्तु अन्यत् किमपि वक्तव्यं अग्रे अस्ति क्षेपे इति सूत्रं क्षेपे इत्यस्य अर्थः अस्ति निन्दार्थे तर्हि विषयसप्तमी अस्ति क्षेपे इति इत्युक्ते निन्दार्थे गम्यमाने यः कोऽपि सप्तम्यन्तं पदमस्ति तेन सह अन्यत् तान्तप्रत्ययान्तशब्दः अस्ति चेत् तत्र तयोः मध्ये समासः जायते अपि च विकल्पेन समासः जायते तत्पुरुषसमासः जायते तर्हि अत्र उदाहरणमस्ति अवतप्ते नकुलस्थितं तव इतत् इति अस्ति तस्य तर्हि तत्र अवतप्ते इति सप्तम्यन्तं पदमस्ति परन्तु निन्दायाम् अस्ति इत्युक्ते निन्दार्थे अस्ति अतः तेन सह अत्र नकुलस्थितम् इति तान्तशब्दः तयोः मध्ये समस्तपदं जायते समासः भूत्वा अवतप्ते नकुलस्थितम् इति भवति अत्र कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषया वयं जानीमः कृदन्तपदस्य अपि ग्रहणं भवति अपि च गतिपूर्वक कारकपूर्वकस्य च अपि ग्रहणं भवति एतादृशशब्दाः सन्ति चेत् अपि च सप्तम्यन्तं शब्दाः सन्ति चेत् अपि अत्र क्षेपे इति सूत्रेण समासः जायते तर्हि प्रवाहे मुद्रितम् इति अपि अस्ति भस्मनिहुतम् उदके विशीर्णम् इति अपि समस्तपदं तत्र सप्तम्यन्तं सप्तमी विभक्तेः लुक् न जायते इति अपि अस्ति अस्ति तावदेव अस्ति खलु तत्र क्षेपे इत्यस्मिन् सूत्रे अन्तिमम् अग्रिमसूत्रमस्ति अत्र पात्रे समितादयश्च सप्तमी तत्पुरुषविधायकसूत्रं पात्रे समितादयश्च अत्रापि निन्दार्थे ये शब्दाः सन्ति तत्र पात्रे समिता इति आदिशब्दः अग्रे अन्यशब्दाः सन्ति तेषां निपातसंज्ञा भवति अपि च तत्र तत्पुरुषसंज्ञा अपि भवति तर्हि यद्यपि अत्र विभाषा इत्यस्मिन् अधिकारे अस्ति परन्तु तस्य सम्बन्धः अत्र न भवति यतोहि यदा व्यस्य प्रयोगं कुर्मः चेत् निन्दा न अवगम्यते अपि च सप्तमविभक्तेः अलुक् अपि निपात्यते इति अपि अस्ति अतः अत्र उदाहरणानि सन्ति पात्रे समिताः इति तर्हि समितः इत्युक्ते समागतः इति अस्मिन् अर्थे अस्ति तर्हि भोजनसमये एव सङ्गताः न तु कार्ये अतः पात्रे समिताः इति भवति समस्तपदं गेहे शूरः गेहे नर्दिः इति अपि समस्तपदानि जायन्ते तर्हि अत्र पात्रे समितादयः इति आरभ्य ये शब्दाः सन्ति केचन परिगणितशब्दाः ते एव एतस्मिन् सूत्रे अन्तर्भूताः भवन्ति अत्र बहवः शब्दाः सन्ति अग्रे तु उदाहरणानि सन्ति पात्रे समितागणे बहवः शब्दाः सन्ति पितरि शूरः गेहे मेहि गर्भे तृप्तः अन्यान्यपि उदाहरणे वयं दृष्टवन्तः समीचीनम् इत्युक्ते अत्र सप्तमी तत्पुरुषस्य विषये बहूनि सूत्राणि सन्ति परन्तु अस्माकम् अवधानं तु सप्तमी शौण्डैः इत्येव प्रधानभूतम् अस्ति सूत्रं तत् सम्यक्तया ज्ञायते चेत् इदानीं पर्याप्तम् अन्यानि सूत्राणि सन्ति इति अवगच्छामः चेत् पर्याप्तं तर्हि इदानीं तत्र अस्माकं विषयः अस्ति प्रकृतविषयः अस्ति षष्ठीतत्पुरुषसमासः इति तत्र षष्ठीतत्पुरुषसमासस्य तत्र विषये मेव महोदय भवान् एव वदतु षष्ठीतत्पुरुषसमासस्य विषये अस्तु प्रथमतया अत्र क्रमेण वयं द्वितीयतत्पुरुषसमास आरभ्य पञ्चमी अपि च सप्तमी तत्पुरुषसमासपर्यन्तं सर्वं पठितवन्तः तदनन्तरम् अधुना षष्ठीतत्पुरुषसमासः इति विषयः आगच्छति यतोहि अत्र बहूनि सूत्राणि सन्ति अपि च अत्र प्रथमं सामान्यसूत्रमस्ति अत्र षष्ठीशेषे इति तर्हि तेन सूत्रेण अत्र
षष्टिविभक्तिः यत् पदं षष्टिविभक्त्याम् अस्ति तेन सह अन्यत् सुबन्तपदमस्ति चेत् समासः जायते इति सामान्यचिन्तनम्। अत्र षष्टिविभक्तिः केन सूत्रेण षष्टिसमासः? षष्टि इत्यनेन षष्टि इत्यनेन, परन्तु षष्टि इति सूत्रेण समासः जायते, परन्तु षष्टिविभक्तिविधानं सूत्रं किम् इति चेत् षष्टिशेषे इति। क्षम्यतां, तदेव अत्र अस्मिन् सूत्रे षष्टिशेषे इति सूत्रं मुख्यमस्ति, यतोहि तेन सूत्रेणैव षष्टिविभक्तिः जायते। तर्हि तत्रापि अर्थद्वयं भवति इति वयं पठितवन्तः। यत्र सम्बन्धः अस्ति तत्रापि षष्टिविभक्तिः विधानं भवति, अन्यत् तु कारकषष्टि इति अपि अस्ति। तर्हि कर्मादि ये कारकाणि सन्ति तेषां सह सम्बन्धमात्रविवक्षा अस्ति चेत् अपि षष्टिः भवति। अपि च इत्युक्ते विवक्षा नास्ति चेत् तत्र षष्टिविधानं भवति, तदेव कारकषष्टि। अन्यथा तु पदयोः मध्ये सम्बन्धः वर्तते चेत् तत्र स्वस्वामिभावसम्बन्धः इत्यादि सम्बन्धाः सन्ति, तत्र सम्बन्धषष्टिः अपि जायते। इत्युक्ते सम्बन्धषष्टिः इत्यत्र कारकम् अप्राप्तम् अस्ति, कारकस्य प्राप्तिः नास्ति, कारकम् अप्राप्तम् अस्ति, परन्तु तत्र केवलं सम्बन्धस्य ज्ञानं यत्र भवति तत्र सम्बन्धमात्रे षष्टि। यत्र कारकं प्राप्तम् अस्ति परन्तु कारकस्य विवक्षा नास्ति तदानीं कारकषष्टि इति भेदः अस्ति अनयोः इति। अत्र वस्तुतः षष्टिशेषे इति सूत्रे षष्टिविधानम् अर्थद्वये भवति, सम्बन्धषष्टि कारकषष्टि इति। अस्तु, अत्र वस्तुतया षष्टि इति सामान्यसूत्रेण समासः जायते, परन्तु इतोपि अग्रे विस्तृतरूपेण वयं कुत्र चिन्तितवन्तः इत्युक्ते षष्टिविधानं कथं भवति इत्यस्य एव बहु दीर्घचिन्तनम् अस्मिन् करपत्रे अस्ति। यतोहि षष्टि कथं जायते, कस्मिन् अर्थे जायते इति न ज्ञायते चेत् तत्र समाससूत्रस्य प्रवृत्तिः सम्यक्तया प्रवृत्तिं कर्तुं न शक्नुमः खलु। कस्मिन् अर्थे षष्टिविधानं भवति इति ज्ञायते चेत् तदनुगुणं तत्र समासः भवति वा न वा इति चिन्तयितुं शक्नुमः खलु। तत्र सामान्यसम्बन्धमात्रे षष्टि इति चेत् दशरथस्य पुत्रः इति वयं वदामः चेत् सम्बन्धमात्रे षष्टि, जन्यजनकभावः अस्ति। अथवा मम धनम् इति वदामः चेत् तदानीं स्वस्वामिभावसम्बन्धः अस्ति। इदानीं कारकषष्टि इति वयं वदामः चेत् मातरं स्मरति इति, मातरम् इति तत्र कर्मकारकं प्राप्तमस्ति, मातरं स्मरति, परन्तु कश्चित् कर्मत्वेन वक्तुं न इच्छति, कर्मणः विवक्षा नास्ति, तदानीं सः किं करोति इति चेत् मातरम् इत्यस्य स्थाने मातुः इति षष्ट्यन्तपदस्य प्रयोगं करोति, मातुः स्मरति इति वदति। तर्हि अत्र अत्र कारकषष्टिः अस्ति, कर्मकारकं प्राप्तमस्ति परन्तु विवक्षा नास्ति इति कृत्वा तत्र षष्टिविभक्तिः जाता इति कृत्वा मातुः स्मरति इति कारकषष्टिः तत्र अस्ति। तर्हि इदानीं क्षम्यतां भगिनि, एकः प्रश्नः। तत्र सम्बन्धषष्टिविषये भवती उक्तवती तत्र कारकप्राप्तिः नास्ति, तदा एव द्वयोः शब्दयोः मध्ये सम्बन्धः अस्ति, अतः सम्बन्धषष्टिः। परन्तु तत्र दशरथस्य पुत्रः इत्यत्र तु कारकं प्राप्तं खलु। पुत्रः इति प्रथमविभक्त्याम् अस्ति। अत्र राज्ञः पुरुषः, तत्रापि राज्ञः इति प्रथमविभक्त्याम् अस्ति, पुरुषः प्रथमविभक्त्यां। तर्हि कर्तृकारकं न यस्य षष्टिविभक्तिः जायते तस्य कारकत्वं नास्ति इति, अन्यपदस्य कारकत्वं नास्ति इति न। राज्ञः इति शब्दः अपि च पुरुषः, राज्ञः पुरुषः इति, राज्ञः अपि च पुरुषः, अनयोः मध्ये राज्ञः इति शब्दः कर्मकारकं नास्ति, पुरुषः इति शब्दस्य कारकं नास्ति अत्र। अथवा तत्र क्रियापदेन सह तत्र कारकत्वेन राज्ञः इति शब्दस्य अन्वयः नास्ति। इदानीं राज्ञः पुरुषः अस्ति इति वयं वदामः चेत् अस्ति इति क्रियापदेन राज्ञः इति पदस्य सम्बन्धः एव नास्ति खलु। अतः एव कारकं न प्राप्तं, सत्यं कारकं न प्राप्तं, कारकम् अप्राप्तम् इति कृत्वा तत्र षष्टिविभक्तिः, कारकं न प्राप्तं, सम्बन्धमात्रे षष्टि। पुरुषः इत्यस्य कर्तृकारकम् अस्ति इति भिन्नवार्ता, तत्र अस्माकम् अवधानं नास्ति। भगिनी एकः प्रश्नः अस्ति, षष्टिशेषे सम्बन्धः, षष्टिशेषे तु 2350 सूत्रसङ्ख्या अस्ति,
सः षष्ठीशेषे अन्तर्गत अष्टाध्याये षष्ठी भवति परन्तु समासः न भवति, तर्हि षष्ठीशेषे इति उक्तः। परन्तु कारकषष्ठी अन्यविषयः। कारकषष्ठी विवक्षा नास्ति, अविवक्षा अस्ति, तर्हि एव षष्ठी शेषे विवक्षा अस्ति। अविवक्षा विवक्षा प्रति गच्छति। विवक्षा न अविवक्षा विवक्षा प्रति गच्छति इति नास्ति, तथा नास्ति। षष्ठीशेषे इति तत्र तु विभक्तिसम्बन्धसूत्रम् अस्ति, विभक्तिविधानसूत्रमस्ति षष्ठीशेषे इति। कुत्र षष्ठीविभक्तिः भवति? यदा षष्ठीविभक्तिः अस्ति तदानीमेव षष्ठीतत्पुरुषसमासः भवति वा न वा इति चिन्तनं। प्रथमतया षष्ठीविभक्तिः कस्मिन् अर्थे विहिता अस्ति षष्ठीविभक्तिः इति अस्माभिः प्रथमतया चिन्त्यते। तर्हि षष्ठीविभक्तिः अर्थद्वये भवितुमर्हति। सम्बन्धमात्रे षष्ठी अथवा कारकषष्ठी इति अर्थद्वये भवति। उभयत्रापि समासः भवितुमर्हति। षष्ठी इति सूत्रेण समासः उभयत्र भवितुमर्हति। कुत्र समासः न भवति इति चेत् तत्र इतोपि षष्ठीविभक्तिः भवति। तत्तु सा षष्ठी तु प्रतिपदविधाना षष्ठी इति उच्यते। प्रतिपदविधाना षष्ठी इत्युक्ते तत्र षष्ठीशेषे इति सूत्रेण साधारणतया षष्ठीविभक्तिः भवति। शेषार्थे षष्ठीविभक्तिः भवति। उक्तात् अन्यः शेषः। उक्तः कः इति चेत् अन्याः विभक्तयः उक्ताः। प्रथमाविभक्ति, द्वितीयाविभक्ति, तृतीया इति सर्वाः विभक्तयः उक्ताः। उक्ताद् अन्यः अस्ति शेषः। शेषः अर्थद्वये भवति, सम्बन्धमात्रे भवति अथवा कारकषष्ठी इति भवति इति वयं जानीमः। इदानीम् एतत् सूत्रं कृत्वा तत्पश्चात् अन्यानि सूत्राणि अपि पाणिनिना कृतानि, यत्र षष्ठीविभक्तेः विधानं भवति, यत्र प्रतिपदम् उच्चार्य षष्ठीविभक्तिविधानं भवति। तत्र किम् 8 वा 9 सूत्राणि सन्ति, यत्र प्रतिपदम् उच्चार्य एतादृशपदम् अस्ति चेत् षष्ठीविभक्तिः भवति, एतादृशपदम् अस्ति चेत् षष्ठीविभक्तिः भवति इति उच्यते। तर्हि इदानीं प्रश्नः भवति, षष्ठीशेषे इति सूत्रेण एव एतादृशपदानामपि षष्ठीविभक्तिः भवितुमर्हति खलु? यतोहि षष्ठीशेषे इत्यत्र विशेषतया एतादृशपदं भवेत् इति नोक्तं। पदं यत्किमपि भवतु, षष्ट्यन्तं पदं सम्बन्धार्थे अस्ति अथवा कारकषष्ठी अस्ति चेत् समासः किं षष्ठीविभक्तिः भवति इति सूत्रार्थः। तर्हि पुनः किमर्थं पाणिनिना अत्र प्रतिपदम् उच्चार्य षष्ठीविधानं कृतम् इति चेत् अत्र प्रतिपदविधाना षष्ठी इति किमर्थम् उच्यते इति चेत् प्रतिपदम् उच्चार्य या षष्ठीविभक्तिः विधीयते तत्र सर्वत्र समासः न भवति इति कृत्वा प्रतिपदविधाना षष्ठी इति उच्यते। प्रतिपदविधानषष्ठी इति तत्र तृतीयः भागः अस्ति, तृतीयः प्रकारः। अनन्तरम् अन्या अपि षष्ठी अस्ति, कृद्योगे षष्ठी इत्यपि अस्ति। कृद्योगे षष्ठी इत्युक्ते कृदन्तपदस्य योगे षष्ठीविभक्तिः इत्यपि अस्ति। तत्तु अस्माभिः दृष्टं। कर्तृकर्मणो कृति इति सूत्रम्, उभयप्राप्तौ कर्मणि इति सूत्रं, तदपि अस्माभिः दृष्टं। तर्हि आहत्य शेषषष्ठी, सम्बन्धसामान्ये षष्ठी, कारकषष्ठी, कृद्योगे षष्ठी, कृदन्तपदस्य योगे कर्तुः कर्मणः च षष्ठीविभक्तिः भवति इति सामान्यं। परन्तु एकस्मिन्नेव वाक्ये उभयप्राप्तिः, कर्तापि उक्तः कर्म अपि उक्तं चेत् यत्र उभयप्राप्तिः अस्ति तत्र कर्मणः एव षष्ठीविभक्तिः भवति, न तु कर्तुः इत्यपि अस्माभिः दृष्टं। कृद्योगे षष्ठी इति दृष्टम्। अनन्तरं प्रतिपदविधाना षष्ठी इत्यपि दृष्टं। तर्हि कुत्र कुत्र समासः भवति इति चेत् शेषषष्ठी इत्यत्र समासः भवति, सम्बन्धमात्रे अथवा कारकषष्ठी अस्ति चेत् समासः भवति। प्रतिपदविधाना षष्ठी अस्ति चेत् न समस्यते, प्रतिपदविधाना न समस्यते इत्युक्ते तत्र 7 वा 8 सूत्राणि सन्ति यत्र प्रतिपदम् उच्चार्य षष्ठीविधानं भवति, तत्र तु समासः न भवति। कृद्योगे षष्ठी भवति। कृद्योगे षष्ठी भवति इत्युक्ते कर्तृकर्मणो कृति इति सूत्रेण या षष्ठीविभक्तिः विधीयते तत्र तु समासः भवति, परन्तु उभयप्राप्तौ कर्मणि इति अस्ति चेत् तदानीं समासः न भवति। कर्मणि च इति सूत्रेण निषिद्धः अस्ति समासः इति तत्र तावद् अस्माभिः प्राप्तं। तर्हि प्रतिपदविधान इत्यत्र विशिष्ट इत्युक्ते विरलतया एव वयं पश्यामः। तत्र सूत्राणि सन्ति, ञो विदर्थस्य करणे इति आरभ्य व्यवहृपणोः समर्थयोः इति पर्यन्तं, तदनन्तरं कृत्वोर्थप्रयोगे काले इति करणे इति अन्यत् सूत्रमपि अस्ति इति आहत्य
अष्टसूत्राणि सन्ति इति चिन्तयामि। अष्टसु स्थलेषु प्रतिपदविधाना षष्ठी वर्तते, तत्र तु समासः न जायते। कृद्योगे षष्ठी समस्यते, प्रतिपदविधाना षष्ठी न समस्यते। वस्तुतः शेषषष्ठी इति षष्ठीं विहाय अन्यत्र सर्वत्र प्रतिपदविधाना षष्ठी एव अस्ति। प्रतिपदविधाना षष्ठी इति अस्ति, तर्हि अत्र प्रतिपदविधाना षष्ठी अस्ति इति कृत्वा प्रतिपदविधाना षष्ठी न समस्यते इत्यनेन निषेधः एव सर्वत्र भवेत्। परन्तु कृद्योगे षष्ठी तु समस्यते। कृद्योगे षष्ठीसमासः इष्यते इति कृत्वा पुनः वार्तिकं कृतं, कृद्योगा षष्ठी च समस्यते इति उक्तं। तर्हि प्रतिपदविधाना अस्ति चेदपि कृद्योगः अस्ति चेत् षष्ठी समस्यते इति, प्रतिपदविधाना षष्ठी समस्यते न समस्यते इत्यस्य अपवादभूतवार्तिकम् अस्ति इति कृत्वा आहत्य अत्र त्रिषु स्थलेषु समासः भवति। षष्ठीशेषे इत्यत्र समासः भवति। प्रतिपदविधाना इत्युक्ते त्रिषु तत्र त्रीणि स्थलानि सन्ति। षष्ठीशेषे इत्यत्र समासः भवति। प्रतिपदविधाना इत्युक्ते अष्टसु स्थलेषु ण्योविदर्थस्य करणे इति आरभ्य व्यवहृपणोः समर्थयोः कृत्वर्थप्रयोगे कालादिकरणे इति अन्यत् सूत्रम्। एषु स्थलेषु षष्ठीसमासः न भवति। अनन्तरं कृद्योगे षष्ठी समस्यते इत्युक्ते यत्र कर्तृकर्मणो कृति इति सूत्रेण षष्ठीविभक्तिः जायते तत्र समासः भवति। उभयप्राप्तौ कर्मणि इत्यत्र समासः न भवति इति आहत्य त्रीणि स्थलानि सन्ति। एकं तु षष्ठीशेषे सम्बन्धसामान्यकारकषष्ठी इति एकं स्थलं। द्वितीयं तु प्रतिपदविधाना षष्ठी अष्टसु स्थलेषु समासः न भवति। कृद्योगे कर्तृकर्मणो कृति इति सूत्रेण या षष्ठीविभक्तिः भवति तत्र समासः भवति। उभयप्राप्तौ कर्मणि इत्यपि कृद्योगः वर्तते, परन्तु तत्र समासः न भवति, निषिद्धः वर्तते कर्मणि च इति सूत्रेण इति एतत् सर्वम् अस्माभिः दृष्टमासीत्। तत्र षष्ठी इति सूत्रेण समासः विधीयते। षष्ठी इति सूत्रेण समासः विधीयते। तर्हि षष्ठी इति सूत्रेण समासः कुत्र विद्यते इति इदानीमेव मया उक्तं। षष्ठी इति सूत्रेण सम्बन्धसामान्ये षष्ठी समासः जायते, कारकषष्ठी अस्ति चेत् समासः जायते, कृद्योगे षष्ठी अस्ति चेत्, कृद्योगा षष्ठी अस्ति चेत् समासः जायते, प्रतिपदविधाना षष्ठी न समस्यते इति तत्सर्वं दृष्टं। तत्र सामान्य उदाहरणम् अस्ति, मम धनं मद्धनम् इति भवति, अथवा मम पुस्तकं मत्पुस्तकम्, अथवा राज्ञः पुरुषः इति सामान्य उदाहरणं राजपुरुषः इति तत्र समासः भवति। महोदय अत्र मत् पुस्तकम् इति पञ्चमी सूचयति वा? न, मत्पुस्तकं पञ्चमी न सूचयति। मम पुस्तकम् इति अस्ति खलु, मम पुस्तकम् इति तत्र मम पुस्तकम् इत्यस्य अस्मत् इति प्रातिपदिकम् अस्ति। अस्मत् पुस्तकम् इति भवेत्, परन्तु तत्र अस्मत् इत्यस्य स्थाने विशेष आदेशः भवति, मत् इति आदेशः भवति। तत्र अस्मत् इत्यस्य प्रत्योत्तरपदयोश्च इति सूत्रेण तत्र आदेशः भवति। अस्मद् इति म पर्यन्तस्य तत्र म इति आदेशः भवति। अस्म इति पर्यन्तं म इति आदेशः भवति। मत् इति भवति, मत् पुस्तकम्। अस्तु अस्तु महोदय। किं केनचित् पृष्टं वा किमपि? अस्तु, इति षष्ठीसूत्रेण समासः जायते। तत्पश्चात् अस्माभिः किम् उक्तम् इति चेत् तत्र यत्र षष्ट्यन्तं पदम् अस्ति अनन्तरं प्रथमान्तं पदम् अस्ति तत्र षष्ठीसमासः जायते वा इति चेत् केषु स्थलेषु षष्ठीसमासः न जायते तस्य अपवादभूतम् अस्ति। चत्वारि सूत्राणि। पूर्वापरधरोत्तर उत्तरम् एकदेशी नैकाधिकरणे, पूर्वापर अधर उत्तरम् एकदेशी नैकाधिकरणे इति सूत्रम्। अर्धं नपुंसकं, द्वितीय तृतीय चतुर्थ तुर्याणि अन्यतरस्यां कालाः परिमाणिना इति सूत्रं। चत्वारि सूत्राणि। पूर्वापरधरोत्तरम् एकदेशी नैकाधिकरणे इति सूत्रार्थः कः इति कः वदति? विजयलक्ष्मी भगिनी वक्तुमिच्छति वा? हरि ओम्। श्रूयते वा मम ध्वनिः? भवत्याः ध्वनिः श्रूयते। आम् आं महोदय, श्रूयते एव। अस्तु अस्तु।
तर्हि तत्र कः तत्र किं विनयमहोदय वदति वा पूर्वापरादरोत्तरम् एकदेशीनैकाधिकरणे इति सूत्रार्थः? आं भगिनी, यथा भगिनी एव उक्तवती, एकदेशी समासः अस्ति अत्र। एकदेशी समास आधारेण षष्ठी समासस्य अपवादः अस्ति। यथा पूर्वं कायस्य, तर्हि कायस्य तो षष्ठ्यन्तं शब्द अस्ति, परन्तु अत्र उत्तरपदकाय भवति, तर्हि पूर्वं कायस्य पूर्वकायः भवति या अपरं कायः भवति, अधरम् इत्यादि। तर्हि प्रश्नः उदेति अत्र केवल अग्रे पश्यामि, सामान्यतया अवयवीवाचकात् शब्दात् षष्ठी भक्ति अपि च अवयववाचकात् प्रथमा भवति। मम हस्तः इति वदामः चेत् मम शरीरम् अवयवी हस्त अवयवः। मम इति अवयवीवाचकस्य पदस्य षष्ठी विभक्तिः, हस्त इति अवयवस्य प्रथमा विभक्ति भवति। तथा एतेषु उदाहरणेषु अवयवीवाचकस्य पदस्य अवयववाचकेन सह षष्ठी तत्पुरुषः भवति। यथा राज्यः हस्तः, राजहस्तः, राज्यः पादः, राजपादः, गुरुचरणं, गुरुचरणं। तत्र प्रश्नः उदेति, अत्र उदाहरण कथं, उदाहरणम् अपि कथं दत्तः? यदि वयं केवल एकक्षणं भगिनी, अहं केवलं उपरि गच्छामि। पूर्वाधर सम्बन्धे अस्ति, तर्हि राजहस्तः, राज्यः हस्तः, तर्हि राज्यहस्तः उदाहरण। अत्र महत्त्वं कः? पूर्वं कायस्य तो वयं जानीमः, कायस्य षष्ठ्यन्तम् अस्ति, परन्तु काय षष्ठ्यन्तं यदि षष्ठी अस्ति तो प्रथमा पूर्व आगच्छति, परन्तु अत्र तो काय उत्तरपद अस्ति, तर्हि अत्र अपवादः अस्ति। षष्ठी सूत्रस्य अपवादः अस्ति पूर्व एकदेशी समास, पूर्व अधर इत्यादि। परन्तु मम प्रश्नः केवलं नास्ति, तत्र अहम् अवगच्छामि, यथा राज्यः हस्तः, राजहस्तः अत्र कथं निष्पन्नः अहं सम्यक्तया न जानामि। राज्य न न न अत्र किमपि नास्ति। राज्ञः हस्तः इति तत्र षष्ठी तत्पुरुषसमासः अस्ति, अवयव अवयवी भावः अस्ति। तत्र राजा इत्यस्य कश्चन अवयवः अस्ति हस्तः इति कृत्वा यत्र अवयव अवयवी भावः अस्ति तत्र षष्ठी तत्पुरुषसमासः एव भवति सामान्यतया। एवं कायस्य पूर्वभागः इति वयं वदामः चेत् कायस्य कश्चन भागः, कायः इति अवयवी अस्ति, तत्र तस्य अवयवः अस्ति पूर्वभागः, तर्हि तत्रापि कायपूर्वः इति समासः स्यात् खलु। किमर्थम् अत्र पूर्वकायः इति समासः अस्ति इति चेत्, यथा भवान् उक्तवान् इदानीमेव, तत्र विशिष्टसूत्रमस्ति, षष्ठी इति सूत्रस्य अपवादभूतसूत्रमस्ति इदं, पूर्व अपर अधर उत्तरम् एकदेशी नैकाधिकरणे इति सूत्रमस्ति। अनेन सूत्रेण षष्ठीसमासस्य विपरीतक्रमः इष्यते अत्र। तत्र षष्ठ्यन्तं पदं पूर्वपदं न भवेत्, उत्तरपदं भवेत् इति तदर्थम् अत्र सूत्रं कृतं। तदर्थम् अत्र पूर्वं कायस्य पूर्वकायः इति समासः जायते, न तु कायपूर्वः इति। अवयवी भाव षष्ठी सूत्रस्य अन्तर्गतः वयं जानीमः अस्ति, अवयवी भाव अस्ति, परन्तु अत्र प्रायः किञ्चित् अन्य विषयः अस्ति। परन्तु राजहस्तः अहं
अत्र जानामि न अन्यविषयः किमपि नास्ति, अन्यविषयः नास्ति, स एव विषयः। अत्र सामान्यतया अवयवीभावः यत्र भवति तत्र षष्ट्यन्तपदस्य प्रयोगः भवति। राज्ञः मम हस्तः इति अहं वदामि चेत् मम इत्यस्य षष्ठीविभक्तिः जायते, तदानीं तत्र षष्ठी तत्पुरुषसमासः जायते सामान्यतया। परन्तु अत्र पूर्वकाय तो जानीमः, परन्तु राज्यहस्त इदानीम् अहं जानामि, तर्हि अव्ययीभावसमासः अस्ति। तत्र अव्ययीभावः नास्ति, न अव्ययीभावः न, तत्र षष्ठीसमासः एव, षष्ठीसमासः एव। अहम् अव्ययीभावश्च न वदामि, अहं केवल अवयवी वदामि। अवयव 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 अवयवी अवयव अवयवी वदामि। अव्ययं तु वयं पठितवान् लाङ्ग् टैम् बेक्। अपि च अत्र अन्यत् वक्तव्यं यत् इत्युक्ते एकदेशीसमासः केवलं पूर्व अपर अदर उत्तरम् इति शब्दाः भवेत्। इत्युक्ते यत्र कुत्रापि अवयव अवयवीभावः अस्ति तत्र एकदेशीसमासः भवति इति न, तत्र तु पूर्व अपर अदर उत्तर इति शब्दाः भवेत्। अथवा तत्र विशेष अन्येन सूत्रेण ज्ञापकं किमपि अस्ति चेत्, यथा तत्र सायाह्नः इति अस्ति, अथवा मध्याह्नः, अन्नः शब्देन अपि समासः एकदेशीसमासः भवति, रात्रिशब्देन सह अपि एकदेशीसमासः भवति इति तत्र एतादृशस्थलेषु एव भवति, अन्यत्र न भवति। पूर्व अदर उत्तर, पूर्व अपर अदर उत्तर, अनन्तरम् अन्नः शब्दः, सायाह्नः, मध्याह्नः, अपराह्नः, मध्यरात्रः अथवा रात्रेः पश्चिमरात्रः इति तत्र तादृशस्थलेषु एव एतानि विशिष्टस्थलानि सन्ति, अत्र एव समासः, अन्यत्र नास्ति। ओके, अस्तु, धन्यवादः महोदय। इदानीं भगिनी एकत्वसङ्ख्या विशिष्टेन यानि एकम् एव भवेत्, समूहः न भवेत् इति साधु इति अर्थमस्ति साधु? आमां, पूर्वं कायानाम् इति वदति चेत्, पूर्वं कायानाम् इति वदति चेत् एकस्मिन् अधिकरणे नास्ति, भिन्न अधिकरणानि सन्ति खलु कायस्य। तत्र कायस्य स्वामी भिन्न स्वामिनः सन्ति इति कृत्वा तत्र एकदेशीसमासः न भवति, एकमेव अधिकरणं भवेत्। धन्यवादः। इति कृत्वा एकत्वसङ्ख्या विशिष्टेन अवयववाचिना इति उक्तम्, अवयवीवाचिना इति उक्तम्। तत्र एकत्वमेव भवति, कायः इति एकवचने एव भवेत्, बहुवचने द्विवचने अस्ति चेत् एकदेशीसमासः न भवति, व्यस्तप्रयोगः एव भवति। अस्तु, तर्हि इदानीम् अर्धं नपुंसकम् इति सूत्रं तत्र सरला भगिनी भवती वदतु। अर्धनपुंसकमिति अर्धमिति पदम् एकदेशीन अधिकरणेन सह सम्यस्यते, तत्पुरुषसमासः भवति। अर्धमिति द्रव्यस्य ये अर्धं भवति, भागद्वयं समान एव भवेत्, न तु एकम् अधिकम् एकं न्यूनम् इति भवेत् न अस्ति, समान अंश यत् भवति तत्र इति अर्धनपुंसकं समासः भवति। अनेन अर्धनपुंसकम् इति सूत्रस्य प्रसक्तिः भवति, अपि विभाषा इति तत्पुरुषसमासः भवेत् इति विकल्पेन भवति। अर्धनपुंसकम् इति एकदेशिना सुपासः अधिकरणे भवति। उदाहरणमस्ति अर्धं पिपल्या, तो पिपल्याः इति यत् अर्धं शब्दम् इति तस्य उपसर्जनसंज्ञा भवति, पूर्वनिपातः भवति, षष्ट्यन्तं पदम् इति उत्तरपदं भवति, तस्य समासः भवति अर्धपिपीली। इदानीं पिपीली इति अस्ति यत्र तस्य विभक्तित्वम् अस्ति। वयं दृष्टवन्तः एकं वाटिकमध्ये अपूर्वनिपाते यत् अस्ति तत्र नियतविभक्तित्वम् अस्ति, तस्य पूर्वनिपात न भवति। तो पिपल्या इति उत्तरपदम् अस्ति, तो पूर्वनिपात नास्ति, तस्य अन्य प्रयोजनम् अस्ति, यदा गौ स्त्रियोम् इति ह्रस्वत्वं भवति। तो किन्तु अत्र पिपली इत्यस्य ह्रस्वत्वं न भवति इति
तस्य अर्थम् एकविभक्ति यत्र वार्तिकम् अस्ति एकविभक्तौ किमस्ति एकविभक्तौ षष्ट्यन्तं वचनं यत्र अस्ति तत्र अषष्ट्यन्तवचनम् एकविभक्तौ अषष्ट्यन्तवचनम् तत्र प्रयोजनं न भवति साधु एकविभक्ति च पूर्वनिपाते इत्यनेन तत्र पिपली इति शब्दस्यापि उपसर्जनसंज्ञा भवति चेत् यथा भवती उक्तवती तत्र गोस्त्रीयोरुपसर्जनस्य इत्यनेन ह्रस्वत्वं भवेत् अर्धपिप्पली इति भवेत् परन्तु तथा न भवति यत्र एकदेशी समासः अस्ति यत्र षष्ट्यन्तं पदमस्ति तत्र तु एकविभक्ति च पूर्वनिपाते इत्यस्य प्रसक्तिः न भवति पिप्पल्याः इति षष्ट्यन्तं पदमस्ति खलु यदि षष्ट्यन्तपदस्य एकविभक्ति च पूर्वनिपाते इत्यस्य प्रसङ्गः न भवति अस्तु अतः अत्र उपसर्जनसंज्ञा अस्ति न आगच्छति अत्र उपसर्जनसंज्ञा अपि न आयाति तत्र ह्रस्वत्वमपि न भवति अस्तु अन्यस्मिन् अर्धशरीरस्य इति तदैव समस्तपदं नपुंसकलिङ्गे भवति अर्थः अर्धनपुंसकम् अस्ति अर्धशरीरम् इति भवति अर्ध आसनम् इति समीचीनम् अत्र अर्धशब्दः नपुंसकलिङ्गे अस्ति समांशवाची अस्ति इत्युक्ते सम अंश एकस्य एव पदार्थस्य अंशद्वयं सूचयति इति कृत्वा तत्र अर्धशब्दः नपुंसकलिङ्गे अस्ति देर् आर् टु इक्वल् हाफ्स् अस्मिन् अर्थे शरीरस्य अर्धशरीरं यदि अर्धशरीरम् इति वयं वदामः चेत् शरीरस्य ईक्वल् टु हाफ्स् इति अर्थः यदि शरीरस्य अर्धः शरीरार्धः इति वयं वदामः चेत् शरीरस्य कश्चन भागः इत्येव अर्थः तत्र अर्धशब्दः पुल्लिङ्गे अथवा नपुंसकलिङ्गे अस्ति तत्र अर्धशब्दः अंशः इत्यस्मिन् अर्थे अपि भवति यदि समांशः इति अपि अर्थे भवति अंशः इति अपि अर्थे भवति यदि समांशः अस्ति तदानीम् अर्धं नपुंसकम् इति सूत्रेण समासः जायते एकदेशी समासः जायते अर्धं शरीरस्य इति उक्त्वा अर्धशरीरम् इति समासः भवति तत्र अर्धशरीरम् इत्युक्ते समांशः अर्धम् इति नपुंसकलिङ्गे अस्ति परन्तु यदि तत्र समासः शरीरस्य अर्धः इति उक्त्वा शरीरार्धः इति वदति चेत् तदानीं तत्र तु षष्ठीतत्पुरुषसमासः अस्ति तत्र अर्धशब्दः तत्र समांशः इति नास्ति कश्चन भागः इति एव अर्थः अस्ति यत्र अर्ध शब्द उत्तरपदं भवति तत्र षष्ठी तत्पुरुषसमासः अस्ति तस्य अर्थं भवति समांश द्रव्यस्य यत् पूर्वपदम् अस्ति तस्य समांश नास्ति इति भवति यदि अर्धफलं यदि यथा फलार्थः अस्ति फलस्य समान अर्धभागः नास्ति यदि अर्धफलं वदामि तत्र अर्धस्य भागः समानः अस्ति तत्र एकदेशी समासः भवति अस्तु समीचीनम् अस्तु तर्हि द्वितीया तृतीया चतुर्थतुर्याण्यनेतरस्याम् इति वंशी भगिनी वदति वा आं भगिनि वदामि सूत्रमस्ति द्वितीया तृतीया तुर्याण्यन्यतरस्याम् इति सूत्रमस्ति तृतीया चतुर्थ तुर्य अन्यतरस्याम् इति सूत्रस्य विभजनमस्ति एतत् सूत्रमपि तत्र षष्ठी इति सूत्रस्य अपवादसूत्रमस्ति नियमसूत्रमस्ति यतोहि तत्र षष्ठी इति सूत्रेण यत् पूर्वनिपातः भवति षष्ट्यन्तः शब्दः तत्र षष्ट्यन्तः शब्दः पूर्वनिपातः न भवति एतेषु ये शब्दाः सन्ति सूत्रे द्वितीय तृतीय चतुर्थ तुर्य एते शब्दाः तत्र पूर्वनिपातः प्राप्नोति तत्र वार्तिकेन यत् सरला भगिनी अधुना यत् उक्तं तत्र एकविभक्त्यौ अषष्ट्यन्तवचनम् इति वार्तिकेन कुत्रचित् ध्वनिः अस्ति न तथा नास्ति भगिनी भवती किम् उक्तवती वार्तिकेन किं भवति इति उक्तवती वार्तिकेन तत्र पूर्वनिपातः न भवति किल तत्र न पूर्वनिपातस्य विषयः नास्ति तत्र किम् अस्ति इति चेत् इदानीं वार्तिकस्य प्रसङ्गः नास्ति अत्र
वार्तिकस्य प्रसङ्गः उत्तरपदं यदस्ति उत्तरपदं तत्र पिप्पली इति उत्तरपदमस्ति तत्र अर्धनपुंसकम् इति सूत्रं वयं पश्यामः चेत् अर्धं नपुंसकम् इति पदमेव प्रथमविभक्तौ अस्ति अर्धं नपुंसकं सुप् एकदेशिना सुपा सह समस्यते इति उक्तम् अर्धं नपुंसकम् इति प्रथमविभक्तिः अस्ति इति कृत्वा तस्य उपसर्जनसंज्ञा भवति पूर्वनिपातः अपि भवति अतः एव अर्धं फलस्य इति विग्रहे सति अर्धफलम् इति समासः जायते तत्र क्लेशः नास्ति परन्तु यदा उत्तरपदं स्त्रीलिङ्गपदम् अस्ति यदा तत्र अर्धं पिप्पल्याः इति वयं वदामः चेत् पिप्पल्याः अर्धभागः इति वक्तुम् इच्छामः चेत् तदानीं तत्र प्रश्नः जायते अर्धपिप्पली इति दीर्घ इकारान्तः समासः भवेत् वा अर्धपिप्पली इति ह्रस्व इकारान्तः समासः भवेत् वा इति प्रश्नः सामान्यतया पिप्पली शब्दस्य तत्र एकविभक्ति च पूर्वनिपाते इत्यनेन तस्य किम् उपसर्जनसंज्ञा भवति परन्तु पूर्वनिपातः न भवति सामान्यतया परन्तु अत्रापि पिप्पल्याः इत्यस्य उपसर्जनसंज्ञा भवति वा उपसर्जनसंज्ञा भवति चेत् गोस्त्रियोर् उपसर्जनस्य इत्यनेन ह्रस्वत्वं स्यात् खलु इति प्रश्ने सति तदानीम् अत्र उच्यते यत्र षष्ट्यन्तं पदम् अस्ति तत्र एकविभक्ति च पूर्वनिपाते इत्यस्य प्रसङ्गः न भवति एकदेशीसमासप्रसङ्गे एकविभक्तौ अषष्ट्यन्तवचनम् इति वार्तिकेन तत्र पिप्पल्याः इत्यस्य उपसर्जनसंज्ञा अपि न भवति पूर्वनिपातः इत्यस्य प्रश्नः अपि नास्ति अपि च ह्रस्वत्वमपि न भवति गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वत्वमपि न भवति सत्यं परन्तु अस्मिन् उदाहरणे अपि तदेव अस्ति न तत्र द्वितीयं भिक्षायाः इत्यस्मिन् अपि भिक्षायाः इति उदाहरणं षष्ठ्यन्तं पदमस्ति तस्यापि तत्र पूर्वनिपातः न भवति तत्तु अनन्तरं वक्तव्यं भगिनि अत्र सूत्रार्थे एव भवती उक्तवती खलु वार्तिकेन पूर्वनिपातः न भवति इत्युक्ते तथा नास्ति अस्तु क्षम्यतां तत् मनसि नास्ति अस्तु क्षम्यतां भगिनि पुनः वदामि द्वितीय तृतीय चतुर्थ तुर्य एते शब्दैः सह सुबन्तेन सह तत्र एकत्वसङ्ख्यावाचिनः शब्देन सह तत्र तत्पुरुषसमासः भवति एकत्र संख्यावाची शब्दः इति अधुना एव भगिनी उक्तवती तत्र एकत्वसङ्ख्या एव भवति तत्र छात्रायाः इति भवति छात्राणाम् इति न भवति तत्र तु बहुवचनं न भवति एकस्य शब्दस्य एव अवयववाचिनः शब्दः तत्र भवति इति कारणात् तत्र अस्य सूत्रस्य उदाहरणमस्ति तत्र अत्र अन्यः विषयः अपि अस्ति अस्मिन् सूत्रे अन्यतरस्याम् इति अपि उक्तं यद्यपि तत्र विभाषा इत्यस्मिन् अधिकारे अस्ति किमर्थम् अन्यतरस्याम् इति शब्दस्य प्रयोगः इत्युक्ते तत्र अन्यत् सूत्रमस्ति पूर्णगुणसुहितार्थसदव्यतव्यसमानाधिकरणेन इति सूत्रेण एते द्वितीयः तृतीयः चतुर्थ एते पूर्णप्रत्ययान्तशब्दाः सन्ति एते शब्दाः यदि तत्र सन्ति तत्र समासस्य निषेधः भवति इति अयं सूत्रं वदति इदं सूत्रं वदति पूर्णगुणसुहितार्थसदव्यतव्यसमानाधिकरणेन कीदृशसमासः भवति तत्र तु षष्ठीसमासः भवति न पूर्णगुणसुहितार्थ षष्ठीसमासः एव भवति न तत्र षष्ठीसमासः न भवति षष्ठीसमासः न भवति अतः अस्मिन् सूत्रे अन्यतरस्याम् इति शब्दः किमर्थं प्रयुक्तमस्ति पाणिना इत्युक्ते तत्र विकल्पेन समासः भवति इति तस्य निषेधः पूर्णगुणसुहितार्थसदव्यतव्यसमानाधिकरणेन इत्यस्य सूत्रस्य निषेधं कृत्वा तत्र पुनः समासः भवति इति इदं सूत्रं वदति द्वितीय तृतीय चतुर्थ तुर्य अन्यतरस्याम् इति सूत्रं पुनः तत्र समासः भवति इति वदति अस्य सूत्रस्य उदाहरणमस्ति द्वितीयं दीक्षायाः पुनः कीदृशसमासः भवति षष्ठी तत्पुरुषसमासः षष्ठीसमासः अपि विकल्पेन भवति इत्युक्ते एकदेशीसमासः अपि भवति विकल्पेन षष्ठीसमासः अपि भवति अन्यस्मिन् पक्षे व्यस्तप्रयोगः अपि भवति सत्यं क्षम्यतां भगिनि अहं
तत्र न उक्तवती एकस्मिन् पक्षे तु एकदेशीसमासः भवति एकस्मिन् पक्षे षष्ठीतत्पुरुषसमासः अन्यस्मिन् तु व्यस्तप्रयोगः अपि भवति अतः तत्र उदाहरणमस्ति द्वितीयं भिक्षायाः तत्र द्वितीयम् इति शब्दः तत्र पूर्णप्रत्ययान्तशब्दः अस्ति तत्र भिक्षायाः इति षष्ट्यन्तः शब्दः अस्ति षष्ठी इति समासेन तत्र समासः भवेत् पूर्वनिपातः भवति परन्तु एकदेशीसमासः इति मत्वा तत्र पूर्वनिपातः न भवति द्वितीयशब्दः एव पूर्वनिपातः भवति पूर्वनिपातं प्राप्नोति अपि उपसर्जनसंज्ञा भूत्वा द्वितीयभिक्षा इति एकदेशीसमासः भवति षष्ठीसमासः तु भिक्षायाः द्वितीयम् इति भवति तत्र तु भिक्षा षष्ठी इति समासेन तत्र भिक्षा इति शब्दः भिक्षायाः इति शब्दः तत्र पूर्वनिपातः प्राप्नोति उपसर्जनमपि उपसर्जनसंज्ञा अपि प्राप्नोति इति कारणात् भिक्षा द्वितीयम् इति भवति व्यस्तप्रयोगे तु द्वितीयं भिक्षायाः इति एव व्यस्तप्रयोगः अस्ति अपि च भगिनी अत्र इदानीं वदतु अत्र द्वितीयभिक्षा इत्यत्र किमर्थं तत्र भिक्षा इति स्त्रीलिङ्गपदम् अस्ति तस्य किम् उपसर्जनसंज्ञा भवति ह्रस्वत्वं भवति वा किम् अस्ति सत्यं सत्यं तत्र तु भिक्षायाः इति शब्दः तत्र षष्टिविभक्त्याम् अस्ति तत्र तु एकविभक्ति चापूर्वनिपाते इत्यनेन तत्र उपसर्जनसंज्ञा न भवति यतोहि तत्र स्त्रीलिङ्गशब्दः अस्ति अपि च तत्र स्त्रीलिङ्गः एकविभक्ति तदेव स्मरामि इति एकविभक्ति च पूर्वनिपाते इत्युक्ते तत्र एकविभक्त्याम् अस्ति किमर्थं तत्र भिक्षायाः तस्य निषेधः करोति एकविभक्ति च पूर्वनिपाते इति तु जानामि तस्मात् अनन्तरं एकविभक्तौ न कस्य निषेधः किं करोति किं निषेधः एकविभक्ति चापूर्वनिपाति इत्यनेन तत्र उपसर्जनसंज्ञा न प्राप्नोति किल भगिनि तत्र इत्युक्ते तत्र अस्माभिः चिन्तनीयं तत्र अत्र भिन्नभिन्नवाक्येषु भिक्षा इति पदस्य नियतविभक्तिकत्वम् अस्ति वा इति प्रथमतया चिन्तनीयं यदि नियतविभक्तिकत्वम् अस्ति तर्हि एकविभक्ति चापूर्वनिपाते इत्यनेन उपसर्जनसंज्ञा भवितुम् अर्हति तदानीं गोस्त्रीयोरुपसर्जनस्य इत्यनेन ह्रस्वत्वमपि भवितुमर्हति परन्तु अत्र तादृशचिन्तनस्य आवश्यकता अपि नास्ति यतोहि षष्ठ्यन्तपदस्य तु किम् उपसर्जनसंज्ञा अपि न भवति पूर्वनिपातः अपि न भवति किमपि न भवति अतः अग्रे गच्छामः तावदेव तत्र वार्तिकस्य बलेन एवं रीत्या चिन्तयितुं शक्नुमः वार्तिकस्य बलेन वार्तिकं किमस्ति एकविभक्तौ अषष्ट्यन्तवचनम् इति वार्तिकमस्ति खलु सत्यम् एकदेशीसमासे प्रसङ्गे इति कृत्वा अनेन वार्तिकेन उपसर्जनसंज्ञा अपि न भवति एव अतः किमपि अधिकचिन्तनस्य आवश्यकता एव नास्ति षष्ट्यन्तपदमस्ति चेत् अग्रे गच्छामः ह्रस्वत्वमपि न भवति अस्तु अन्यः विषयः अपि अस्ति तस्मिन् तु तत्र तुरीयशब्दस्यापि ग्रहणं भवति तुरीयशब्दस्यते इति वार्तिकेन तत्र तुरीय अपि च तुरीय इति शब्दद्वयमपि स्वीकरोति तत्र अतः पञ्चशब्दाः इति सन्ति पञ्चशब्दाः सन्ति तत्र तेन सह तत्र समासः भवितुम् अर्हति इति तावदेव इति चिन्तयामि भगिनि समीचीनं वा सम्यक् समीचीनं तावदेव उदाहरणानि समानानि केवलं द्वितीया तृतीया चतुर्थ तुर्य तुरीय इति शब्दाः अस्तु तर्हि अत्र ध्वनिः श्रूयते वा इदानीं श्रूयते भगिनि आमाम् इदानीं श्रूयते किमपि समस्या आसीत् बहु किमपि उक्तवती भवती उक्तवती वा भगिनी तत्र मासेन पूर्वः अपि च मासेन पूर्वः इति तृतीय तत्पुरुष तत्र पूर्वकायस्य पूर्वमासस्य इति कर्तुं न शक्यते वा मासस्य पूर्वभागः इति विवक्षा अस्ति चेत् वा तदानीं पूर्वं मासस्य इति कर्तुं शक्यते तदा पूर्वमास अपि च मासपूर्व
इत्यनयोः अर्थे भेदः भवति खलु? आम्, अर्थे भेदः अस्ति। मासेन पूर्वः इत्युक्ते मासेन पूर्वः रामः जातः इति वदति चेत् राम वास् बोर्न् 1 month बिफोर् इति तादृश अर्थः भवति। परन्तु अत्र मासस्य पूर्वम् इति वयं वदामः चेत् तदानीं मासस्य पूर्वभागः इति अर्थः, फस्ट् पार्ट् आफ् द मन्त् इति अर्थः। इफ् यु डिवैड् द मन्त् ईक्वलि, द फस्ट् पार्ट् आफ् द मन्त् इति अर्थः, अथवा कश्चन भागः इति अर्थः। अर्हति खलु? आमां, भवितुमर्हति, भवितुमर्हति। यत्र अवयवी भावः अस्ति तत्र सर्वत्र एकदेशीयसमासः भवितुमर्हति, पूर्व अपर अदर उत्तर इति पदेन सह। अपि च अर्धपिप्पली इत्यत्र उत्तरपदस्य एव विभक्ति परिवर्त्यते खलु? उत्तरपदस्य विभक्तिः एव परिवर्त्यते इत्यस्य अर्थः कः? अर्धपिप्पली अर्धौ पिप्पली इति गच्छति वा इल्ल, अथवा अर्धपिप्पली अर्धपिप्पल्यौ अर्धपिप्पल्यः इति गच्छति वा? अर्धपिप्पली इति स्त्रीलिङ्गशब्दः अस्ति, अर्धपिप्पली इति नदीशब्दवत् शब्दवत्, अतः पिप्पली इत्यस्य एव विभक्ति परिवर्तनं जायते। उत्तरपदस्य प्राधान्यम्। अस्तु, धन्यवादः। तर्हि कालाः परिमाणिना किं वंशी भगिनी किमपि अस्ति वा? तत्र शब्दस्य पूर्वं शब्दस्य प्रयोगेन तत्र यत् मासेन पूर्वम् इति उक्तवती, तत्र समासः अर्थः एव तत्र सम्पूर्णं विद्यते। तत्र बहु क्लेशः अस्ति समासस्य, यदा तत्र प्रयोगं कुर्मः तत्र ध्यानेन कर्तव्यम् इति। आमाम्, पूर्वमासं नो चेत् मासपूर्वः इति वदामः, तत्र अर्थं तु बहु व्यत्यासः अस्ति द्वयोः शब्दयोः। आमाम्, अवश्यम् अवश्यम्। अस्तु, तर्हि इदानीम् अग्रे कालाः परिमाणना इति इदानीं विजयलक्ष्मी भगिनी वक्तुमिच्छति वा? अहं सम्यक् एतत् सर्वं न जानामि भगिनी। अस्तु अस्तु, नास्ति चिन्ता, प्रयत्नं कर्तुमिच्छति चेत् कर्तुं शक्नोति। न पठित्वा एव वक्तुं शक्नोमि, समयः व्यर्थः जायते। अस्तु अस्तु, नास्ति चिन्ता। तर्हि मेहुल् महोदय वदतु। आं भगिनि, तत्र कालः परिमाणिना इति सूत्रमस्ति खलु। तत्र प्रथमतया कालवाचकशब्दः अस्ति, इत्युक्ते तदपि परिच्छेदकवाचकशब्दः अस्ति। तेन सह परिमाणिना अथवा परिमाणवाची शब्दः इत्युक्ते परिच्छेद्यवाची शब्दः सुबन्तः अस्ति। तेन सह विकल्पेन समासः भवति, तत्पुरुषमासः। तर्हि अत्र उदाहरणं पश्यामः चेत् अत्र मासो जातस्य इति व्यस्तप्रयोगः अस्ति। तत्र मासजातः इति समस्तपदम्। अत्र मास इति कालवाचकशब्दः इति वयं जानीमः। अपि च जातस्य इति अस्ति, तदपि तत् किम् अस्ति इत्युक्ते परिमाणम् उच्यमानमस्ति तस्मिन् शब्दे अथवा तेन शब्दे। अतः जातः इति परिमाणे अस्ति, अर्थात् तेन एव अस्माकं पृथक्करणं कर्तुं शक्नुमः। अतः मासजातः इति समस्तपदं जायते, इत्युक्ते अमन्थोल् इति अर्थः। तर्हि अत्र कालवाचकशब्दाः अन्ये अपि सन्ति, संवत्सरः, द्व्यः, त्रयः इत्यादिभिः। तेन सह अत्र जात इति शब्दः अस्ति चेत् तत्रापि परिच्छेदकभावसम्बन्धः अस्ति, अतः तेषां मध्ये अपि समासः जायते। अत्र जातपरिच्छेदकमासः इति विग्रहवाक्यमस्ति, तदेव अस्माकं बोधः भवति। तदेव उदाहरणमस्ति। तर्हि संवत्सरजातः अथवा मासमृतः, संवत्सरमृतः इत्युक्ते मासयोगः किमपि गतः, खादितः, एतादृश परिमाणवाचकाः ये शब्दाः सन्ति तैः सह समासः जायते इति तत्र लिखितं खलु। अन्यत् किमपि? आमां, समीचीनं।
इत्युक्ते जातः इति वयं वदामः चेत् जातः इति शब्देन कश्चन पुरुषस्य सङ्केतः अस्ति। कश्चन पुरुषः जातः, तर्हि जातः इत्यनेन स्टार्टिङ्ग् पायिण्ट् अवगम्यते। स्टार्टिङ्ग् पायिण्ट् यदा अवगम्यते तत्र किमपि तत्र परिमाणम् अस्ति इति अस्माभिः ज्ञायते खलु। परिमाणवाची अस्ति, यस्य परिमाणं यं वयं परिमातुं शक्नुमः खलु जातः इत्यनेन। तर्हि तत्र कालवाचकपदमपि वयं योजयामः चेत् मासः जातस्य इति वयं वदामः चेत् तर्हि इदानीं स्टार्टिङ्ग् पायिण्ट् यदस्ति तस्मात् मासस्य अन्तपर्यन्तं तस्य अवधिः इति अवगन्तुं शक्नुमः। तदेव परिच्छेदकः परिच्छेद्यः इति परिच्छेदकपरिच्छेद्यभावः अस्ति अत्र अनयोः द्वयोः। भगिनी खादिते इति शब्देन न भवति न खादि। भवत्याः पूर्वमपि प्रश्नः आसीत् खादितः इति शब्दः परिमाणवाचकः नास्ति, परिमाणं न सूचयति। इट्स् नाट् गिविङ्ग् यू स्टार्टिङ्ग् पायिण्ट् आफ् सम्थिङ्ग् और एण्डिङ्ग् पायिण्ट् आफ्। तदेव मया दोषेण उक्तम् अत्र खादितः गतः एतादृशं न भवति। एतादृशं मया न श्रुतं, तादृशं न भवति। गतः इत्यपि सत्यम्। अस्तु, तर्हि अस्तु, तर्हि तत्र किम् अरुणा भगिनी भवती वक्तुम् इच्छति वा? मया कथञ्चित् चिन्तितं, तत्र भवती व्यस्ता अस्ति इति कथञ्चित् मया चिन्तितं। किमर्थं तादृशं चिन्तितम् इति न जाने। वक्तुं इच्छति चेत् वदतु कृपया। प्रयत्नं करोमि भगिनि। अधुना षष्टि तत्पुरुषसमासः निषेधकसूत्राणि अस्ति। याजकादिभ्यश्च सूत्र द्वितीय अध्याये तृतीयपादे नवमसूत्र षोडशसूत्रपर्यन्तं सूत्राणि षष्टिसमासः निषेधकसूत्राणि। प्रथममस्ति यजकादिभ्यश्च। यजकादिभ्यश्च अत्र यजकादि इति शब्दैः याजकादिभ्यश्च याजकादिशब्दैः सह समस्यते, विकल्पेन भवति। याजकादि यत्नेन कश्चन गणः अस्ति, अत्र कानिचन शब्दाः अस्ति पठिताः अस्ति। अत्र अनुभूतिसहितसूत्रमस्ति। षष्ठी सुप् याजकादिभिः सुब्भिः सह विभाषा तत्पुरुष समासा च। अत्र तृजकाभ्याम् इत्यनेन तृच् प्रत्ययविधीयते। तत्र यजकादिभ्यश्च सूत्रं निषेधं कृत्वा तृजकाव्यशब्दः अस्ति चेत् षष्ठीसमासः भवति। सम्यक् भगिनि, तदेव न? पुनः वदतु। तृजकाभ्यां कर्तरि इति प्रतिप्रसव सूत्रमेव अत्र दत्तम्। अर्थः अस्ति यजकादिभ्यस्य सूत्रेण प्रथमं भगिनी क्षम्यतां, प्रथमं तृजकाभ्यां कर्तरि इति सूत्रं किं वदति इति वदतु, तदनन्तरं याजकादिभ्यश्च। तृजकाभ्यां तृच् प्रत्ययान्तशब्दाः अत्र कर्ता न सूचयति, ततः सप्तमी भवितुम् अर्हति। परन्तु किं भगिनि? तृच् प्रत्ययान्तशब्दः अक वदतु। तृच् अक द्वयो तृच् अक ओके। नूल् प्रत्ययान्तशब्दः, तृजन्तशब्दः नूल् प्रत्ययान्तशब्दः। सूत्रं किं वदति? अत्र षष्ठी विभक्ति भवितुम् अर्हति इति वदति। कस्य? यजकादिभिः सूत्रं निषेध अस्ति। न यजकादिभिश्च इति सूत्रम् इदानीम् एकक्षणं त्यजतु। इदानीं केवलं तृजकाभ्यां कर्तरि इति सूत्रेण किं जायते इति एकवारं वदतु। कर्तर सूचति, कर्ता इति सूचति पदवान्तं भवतु। न तथा नास्ति भगिनि, किञ्चित् तत्र किञ्चित् भवत्याः अवगमनं वदतु। तृच् वा अक् प्रत्ययोगे या षष्ठी विभक्ति भवति
तस्य योगे समास निषिद्धं भवति इति क्षम्यतां भगिनि त्रिजन्तम् अकन्तम् इत्यस्य योगे कस्य षष्ठीविभक्तिः भवति कृत् योगे षष्ठीविभक्तिः भवति साधु कस्य भवति इदानीं निषेधम् अस्ति न इदानीं कस्य भवति षष्ठी इति एकवारं वक्तव्यम् यथा उदाहरणम् अस्ति कर्मणः षष्ठी भवति अनुक्तकर्म अनुक्तकर्मण साधु जगाभ्यां कर्तरि ओके अत्र पश्यतु अत्र सूत्रे षष्ठी सुप् कर्तरि कर्तरि इति तत्र षष्ठी कर्तरि इति सप्तमी विभक्तिः कस्मिन् अर्थे तत्र कर्तृ के साधु कर्त्रार्थे यः त्रिज् अक इति अस्ति षष्ट्यन्तं सुप् कर्त्रार्थे यः त्रिज् अक अस्ति ताभ्यां सह समासः न भवति इत्यर्थः तर्हि कस्य षष्ठीविभक्तिः जायते त्रिजन्तशब्दस्य अकन्तशब्दस्य इति चेत् कर्मणः एव षष्ठीविभक्तिः भवति कर्तृपदस्य षष्ठीविभक्तिः किमर्थं न भवति उक्तम् अस्ति तत्र कर्तृपदं केन उक्तं कृत् प्रत्ययेन त्रिच् प्रत्ययेन अथवा अकप्रत्ययेन उक्तमस्ति उदाहरणं किम् अस्ति उदाहरणं यथा अपां सृष्टा अस्ति तत्र अपां सृष्टा यत्र भवति अपाम् अस्ति स्रष्टा अस्ति इति भवति कथं सृष्टा स्रष्टा स्रष्टा विष्णुः अपां स्रष्टा स्रष्टा इति कीदृशपदम् इति सृजन्तपदमस्ति इति कर्ता बोधति कर्तारं बोधयति सृज् इति धातुना भवति सृजति अपं स्मरामि कर्मपदं किं भवति यथा रामः अपं सृजति इति भवति यत्र रामेण अपं सृष्टा इति भवति अप् शब्दस्य द्वितीयविभक्तिः का अप् शब्दः सामान्य बहुवचनमेव भगिनि आमां द्वितीयविभक्तिः का इति द्वितीयम् अस्ति साधु अप इति स्त्रीलिङ्गं पदम् आप इति अहं न स्मरामि भगिनि किमस्ति द्वितीयविभक्तिः केनचित् उच्यताम् अपः इति भवति न अपः इति अपः इति चिन्तयामि अपम् इति वा बहुवचनरूपम् आपः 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 अपः अद्भिः अद्यः अद्यः अपाम् अप्सु द्रष्टव्यं भगिनि मया आपः आपः इति अस्ति आपः सृजति ओके रामः आपः सृजति तो कारण कि रामः यदि वयं त्रिच् वा अक् प्रत्यय योजयामः तो इति भवति रामः आपः सृष्टा क्षम्यतां स्रष्टा वा सृजक इति भवति किन्तु इदानीं आपः इति नास्ति इदानीम् अपाम् इति भवति षष्ठी अहम् इदानीं द्वितीय अप इति तस्य षष्ठी विभक्ति कर्तृकर्मणो कृति अनेन भवति अपाम् आगच्छति
तो रामः अपां स्रष्टा इति भवति। तो इदानीम् अपां यत् अस्ति तस्य षष्ठी विभक्ति अस्ति, कृत् योगे षष्ठी इति अनेन भवेत् समासः षष्ठी इति सूत्रेण। तो तत्र अपसृष्टा इति भवितुं शक्नोति, किन्तु सृजकाभ्यां कर्तरि अनेन इति बाधितम्। अपसृष्टा साधु अपसृष्टा, कारणं कि प्रातिपदिकम् अप् अस्ति, अपसृष्टा इति भवेत्, किन्तु इति सृजकाभ्यां कर्तरि अनेन इति बाधितं भवति। तो अपां स्रष्टा एव भवति। अस्तु, समीचीनम्। इदानीं तत्र धन्यवादः भगिनी। इदानीम् अरुणा भगिनी, भवती वदतु, अन्यत् उदाहरणं किमपि अस्ति वा? वदतु, सृजकाभ्यां कर्तरि इति सूत्रस्य अन्यत् उदाहरणं। प्रयत्नं करोमि भगिनि। सृजकाभ्यां व्रजस्य भर्ता। किं भगिनि? व्रजस्य भर्ता। वनस्य अथवा ओदनस्य पाचकः इति वदतु। ओदनस्य पाचकः। ओदनपाचक इति समासपदमस्ति। ओदनस्य पाचकः। ओदनपाचकः इति समासः न भवति खलु? ओदनपाचकः इति समासः न भवति इत्येव विषयः। त्रिजकाभ्यां कर्तरि इति सूत्रेण समासः निषिद्धः अस्ति। त्रिजकाभ्यां कर्तरि इत्यनेन। परन्तु करपत्रे अस्ति यजकादिभ्यश्च इति सूत्रं। तद् अनन्तरं तत्र गच्छामः। वस्तुतः अत्र समासः न भवति। प्रथमतया त्रिजकाभ्यां कर्तरि इति सूत्रेण सृजन्तशब्दस्य योगे कर्मणः या षष्ठीविभक्तिः भवति तस्य योगे समासः न भवति इति प्रथमतया त्रिजकाभ्यां कर्तरि। अत्र ओदनस्य पाचकः इत्यत्र पाचकः इति अकन्तशब्दः अस्ति। अकन्तशब्दस्य योगे ओदनम् इति कर्मपदम् अस्ति। पाचकः इत्यस्य कर्मपदम् ओदनम् इति कृत्वा तत्र समासः न जायते, षष्ठीसमासः न जायते। षष्ठीसमासः निषिद्धः अस्ति। तर्हि अत्र ओदनस्य पाचकः इत्यस्य विवरणं करोतु। कथं तत्र किम् अस्ति कर्मपदम्? ओजनपाचकः ओदनम् इति भवति भगिनि। षष्ठी न भवति, ओदनस्य न भवति। ततः भोजनपाचकः एव भवति। न ओदनपाचक इति न भवति इत्येव मया इदानीम् उक्तं खलु। षष्ठी तत्पुरुषसमासः न भवति अत्र। यत्र तत्र लटिवाक्यं वदतु। ओदनस्य पाचकः इत्यत्र लटिवाक्यं किम् अस्ति? बालकः ओदनं पचति। बालकः ओदनं पचति, तदेव वाक्यम् इदानीं पचति इत्यस्य स्थाने पाचकः इति शब्दं स्थापयित्वा वदतु वाक्यम्। ओदनपाचकः पाचकः अस्ति, अतः भोजनपाचकः। भोजनं नास्ति, ओदनं पाचकः। न पाचकः इति बालकः ओदनस्य पाचकः इति वाक्यं भवति। बालकः, यतोहि पाचकः इत्यनेन कर्ता उक्तः अस्ति खलु, बालकः उक्तः अस्ति इति कृत्वा बालकस्य प्रथमाविभक्तिः बालकः ओदनस्य पाचकः इति। तत्र ओदनम् इति कर्मणः षष्ठीविभक्तिः भवति। कर्तृकर्मणो कृति इति सूत्रेण षष्ठीविभक्तिः भवति। तर्हि अत्र ओदनस्य पाचकः इत्यत्र ओदनस्य इति षष्ट्यन्तपदम् अस्ति। पाचकः इत्यनेन षष्ठी इति सूत्रेण षष्ठीसमासः प्राप्तः अस्ति, परन्तु तस्य निषेधः क्रियते त्रिजकाभ्यां कर्तरि इति सूत्रेण। अतः ओदनपाचकः इति समासः न भवति इति इदं सूत्रं वदति। इदानीं तत्र याजकादिभिश्च इति सूत्रं किं वदति इति चेत् तत्र किं वदति सूत्रं? याजकादिभिः इत्यत्र याजकादि कश्चन गणः अस्ति, तत्र शब्दाः अस्ति। अत्र
षष्ठीसमासः भवितुम् अर्हति निषेधः भवति अत्रापि न अत्र निषेधः नास्ति पूर्वं यः निषेधः कृतः तस्य अत्र पुनर्विधानम् अस्ति अत्र अस्मिन् याजकादिगणे ये शब्दाः सन्ति ते अपि शब्दाः तृजन्ताः अकन्ताः एव याजकादिगणे ये शब्दाः सन्ति ते सर्वे अपि तृजन्ताः अकन्ताः एव तथापि तृजकाभ्यां कर्तरि इति सूत्रेण समासः निषेधः इति समासस्य निषेधः इति दृष्टं परन्तु इदं सूत्रं किं वदति इति चेत् याजकादिगणे अस्ति चेत् तृजन्तः अस्ति तृजन्तः वा भवतु अकन्तः वा भवतु तथापि तत्र षष्ठीसमासः भवति इति वदति इति कृत्वा प्रतिप्रसवः पुनः प्रसवः जायते निषेधस्य अत्र विधानं निषेधस्य विधानम् अस्तु समीचीनं तर्हि धन्यवादः तर्हि इदानीं तत्र सरला भगिनी तत्र समापयति याजकादिदिष्ट इति याजिकादिभ्यश्च अनेन यत् याजकगणे यत् यानि पदानि सन्ति तेषां योगे या षष्ठी भवति तस्य पुनः समासः भवति इति तृजकाभ्यां कर्तरि तस्य प्रतिषेधः अस्ति तो षष्ठी सुप् याजिकादिभिः सुप्पि स विभाषा तत्पुरुषसमासः भवति इति विकल्पेन भवति उदाहरणम् अस्ति यथा भर्ता इति वयं भर्ता इति पदस्य अर्थं द्वयं भवति एकमस्ति पति अस्ति द्वितीयमस्ति भरणं करोति यत्र पतिशब्दः अस्ति तत्र षष्ठी विभक्ति भवितुं शक्नोति यत् भरणं करोति तत्र षष्ठी विभक्ति याजकाभ्याम् अनेन न भवति तो तद् तृजिकाभ्यां कर्तरि न षष्ठी विभक्तिः न भवति इति न षष्ठी समासः न भवति समासः न भवति क्षम्यता सो यदि व्रजस्य भर्ता इति वदामः तत्र व्रजस्य भर्ता इति वदति व्रजस्य भरणं करोति यदि भरणं करोति तत्र भर्ता इत्यस्य व्रजभर्ता इति समासः न जायते किन्तु यदि सीतायाः पति भर्ता सीतायाः भर्ता इति वदामि तो सीता भर्ता इति भवितुं शक्नोति साधु आम् आम् इति अस्ति तत्र बहवः शब्दाः सन्ति अस्मिन् गणे याजकः पूजकः इत्यादयः भगिनी या भवती अस्माभिः दत्तवती इति पूजक परिचारिक पश्यति एतत् पूर्णम् अस्ति आवली याजकाः आमाम् एते शब्दाः एव एते शब्दाः एव अयं गणः आकृतिगणः इति मन्ये इति कृत्वा अन्ये अपि भवितुम् अर्हन्ति तस्य पाचक इति दत्तम् अस्ति अस्माभिः आवल्यां तत् पाचकः इति नास्ति खलु अत्र नास्ति इति कृत्वा परिसेचक पूजक पाचकः इति नास्ति इति कृत्वा पाचकः इत्यनेन समासः न भवति ओदनपाचकः इति समासः न भवति एव इत्युक्ते यत्र समस्तपदस्य अन्ते अक इति श्रूयते अथवा त्रिजन्तं श्रूयते तत्र समासः न स्यात् इति स्मर्तव्यं षष्ठीसमासः न स्यात् इति स्मर्तव्यं तावदेव पर याजकादिगणे अक अपि तृच् तत्र भवति इति एते शब्दाः अस्माभिः स्मर्तव्याः यदि न स्मर्यते तदानीं तत्र द्रष्टव्यं याजकादिगणे के शब्दाः सन्ति इति द्रष्टव्यं तावदेव अस्तु तर्हि अत्र स्थगनं कुर्मः कोऽपि प्रश्नः वा किञ्चित् वदामि वा भगिनि वदतु शार्ट् मध्ये अत्र तृच् अपि णुवल् प्रत्ययस्य योगे यः कर्तृर्थे तृच् णुवल् प्रत्यययोः योगे यः कर्तृकर्मणोः कृति इत्यनेन कर्मणः यः षष्ठी भवति तस्य षष्ठी इति समासविधायकसूत्रेण षष्ठी समासः न भवति तृजकाभ्यां कर्तरि इति निषेधकसूत्रेण
तर्हि तस्य निषेध त्रिजकाभ्यां कर्तरि इत्यस्य निषेधकसूत्रमस्ति याजकादिभिश्च। तत्र याजकादिगणे ये शब्दाः पठिताः सन्ति ते शब्दाः यद्यपि णुवुल् तृजन्त अकन्त शब्दाः भवन्ति तथापि तस्य समासः भवितुम् अर्हति। तर्हि तत्र प्रतिप्रसवः इति उच्यते इति। सम्यक् वा मम अवगमनं? बहु सम्यक् सम्यक् अवगमनं सम्यक् सम्यक् तावदेव। तत्र इक्षूणां भक्षणम् इति न अवगतं भगिनि अग्रिमे वर्गे। किम् इक्षूणां भक्षणम् इति अस्ति खलु। तत्र णुवुल् तृच् प्रत्ययः तु कर्तृर्थे भवति तर्हि णुवुल् तृच् सर्वदा भवति इति न, सर्वदा भवति इति न। कस्मिन् अर्थे विहितः इति अस्माभिः द्रष्टव्यं। भक्षणं भक्षिका इति तादृशशब्दः अस्ति चेत् कस्मिन् अर्थे विहितः इति एकवारं द्रष्टव्यमस्ति तावदेव। तस्मिन् विषये अग्रिमसप्ताहे किञ्चित् पश्यामः। अस्तु धन्यवादः। अस्तु तर्हि अत्र स्थगनं कुर्मः। धन्यवादः भगिनि। धन्यवादः नमस्कारः। सप्ताहे किं सरला भगिनी अग्रिमे सप्ताहे कियत् पर्यन्तं वयं कुर्मः? षष्टि इति एव, षष्टि इति अन्तपर्यन्तं षष्टिपर्यन्तं तदेव अग्रिमसप्ताहे। अस्तु षष्टि समाप्य अस्माभिः तत्र कर्मधारयं प्रति गच्छामः। अस्तु धन्यवादः। अस्तु अतः धन्यवादः एव पुनस्मरणं कृत्वा आगच्छन्तु। नमस्कारः। वीकेण्ड् अपि अस्ति तथा अग्रिमे भगिनी लाङ्ग् वीकेण्ड् अस्ति अग्रिमे सप्ताहे। ओ एवं वा? अत्र विरामं स्वीकुर्मः वा? आं भगिनि। अस्तु तर्हि विरामः उद्घोष्यते। लेबर् डे वीकेण्ड् अस्ति। कालस्य अन्तिम लाङ्ग् वीकेण्ड् अस्ति। अस्तु तर्हि धन्यवादः नमस्कारः।